श्रीगुरुभ्यो नमः। हरि ओम्। ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनां मुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणस्पतः नः शृण्वन्नोतिभिः सेदसाधनम्। प्रणो देवी सरस्वती वाचेभिर्वाजिनीवती धीनामवित्रयवतु। गणेशाय नमः, सरस्वत्यै नमः, श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवम् विश्वं नारायणं देवमक्षरं परमं पदम् विश्वतः परमान्नित्यं विश्वं नारायणं हरिं विश्वमेवेदं पुरुषस्तद्विश्वोपजीवते अधिं विश्वस्यात्मेश्वरगं शाश्वतगं जपमच्युतं नारायणं महाग्नेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरं ब्रह्म तत्त्वं नारायणः परः नारायणपरो ध्यानं नारायणः परः यश्च किञ्चित् जगत्सर्वं दृश्यते श्रूयते वा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविगुं समुद्रेऽन्तं विश्वशम्भुवं पद्मकोशप्रतीकाशुकं हृदयं चाप्यतोमखम् अथो निश्चाविदस्त्यान्तनाभ्यामुपरि तिष्ठते कालमालाकुलं भाति विश्वस्यायतनं महत् सन्ततकं शिलाभिस्त्वलं भत्याकोशसन्निभं तस्यान्ते सुशिरकं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतोमुखः सोऽघ्रभुग्भुभजन्तिष्ठन्नाहारमधिरः कविः तिर्यगोर्धुमतश्याहीरश्मयस्तस्य सन्तता सन्तापयति स्वं देहमापादतलमस्तकः तस्य मध्ये वह्निशिखाणीयोर्ध्वा विवस्थितः नीलतो यतमध्यस्था विद्धुल्लेखे भुवाश्वरः नैवार्षूकवत्तन्वे भीदा वा आस्वत्यनोपमा तस्य आशिखाया मध्ये परमा आत्मा विवस्थितः स ब्रह्म स शिव स हरिः सेन्द्र सोऽक्षर परमश्वराट् ऋतगुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः। नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। ॐ नभ्यः सम्भूतः पृथिव्यैरस आच्छ विश्वकर्मणः समवर्ततादे तस्य त्वष्टावितद्रूपमेधे तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् त्वमेवं विद्वान्नमृतैः भवते अन्यः पन्था विद्यते हनाय प्रजापतिश्शर्तिगर्भे अन्तः अजायमानो बहुधा विजायते तस्य देहा परिजानन्ति योनिम् परेर्थ्येनां पदमिच्छन्ति वेदसः यो देवेभ्यः दपते यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये वृषं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसः हरीश्च ते लक्ष्मेश्च पत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याक्तम् इष्टं मनीषाणाम् अमुं मनीषाणां सर्वं मनीषाणां तच्छय्योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवीर्स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जगातु भेषजम् तन्नो अस्तु ध्युपद सञ्चतुष्पद ॐ शान्तिः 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 सहनाववतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 मेधा देवी जुषमाणा नागात्
द्विष्वाची भद्रासु मनस्य माना पयाजुष्ठानुदमाना दुरुक्तान् बृहत्वदेम विदते सुवीराः त्वयाजुष्टरशर्भवति देवि त्वया ब्रह्मा गदश्रीरुदत्वया त्वयाजुष्टश्चित्रं विन्धते वशुसानो जुषस्वद्रविणो न मेधे मेधां महीन्द्रो ददातु मेधां देवी सरस्वते मेधां मे अश्विना भुवावा दत्तां पुष्करस्रजाम् अप्सरासु च या मेधा गन्धर्वेषु च यन्मनः दैवी मेधा सरस्वते सामाम् मेधासुरभिर्जुषताघ स्वाहा मेधासुरभिर्विश्वरूपा हिरण्यवर्णां जगते जगम्याम् ऊर्जस्वते पयसा बिन्वमाना मेधासु प्रतीकाजुसंख्याम् मयि मेधां मयि प्रजां मयि अग्निस्तेजो ददातु मयि मेधां मयि प्रजां मयीन्द्रियं ददातु मयि मेधां मयि प्रजां मयि सूर्यो व्राजो ददातु हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात् ॐ स्वस्ति प्रजाभ्यां परिपालयन्त्यां न्यायेन मार्गेण महीं महिषाः वो ब्राह्मणेभ्यः शुभमस्तु नित्यम् समस्तलोकाः सुखिनो भवन्तु समस्तलोकाः सुखिनो भवन्तु समस्तलोकाः सुखिनो भवन्तु शान्ति शान्ति शान्तिः गजमुख गणपति देवा गणेश गजमुख गणपति देवा गणेश गजमुख गणपति देवा गणेश गजमुख गणपति देवा गणेश शरणं शरणं देवा गणेश शरणं शरणं देवा गजमुख गणपति देवा गणेश गजमुख गणपति देवा गणेश पार्वती नंदन हे परमेश पार्वती नंदन हे परमेश पार्वती नंदन हे परमेश पार्वती नंदन हे परमेश जय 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 देवा गणेश जय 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 देवा गणेश जय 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 साई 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 देवा गणेश गजमुख गणपति देवा गणेश गजमुख गणपति देवा गणेश शरणं शरणं देवा गणेश शरणं शरणं देवा गणेश गजमुख गणपति देवा गणेश गजमुख गणपति देवा गणेश पार्वती नंदन हे परमेश पार्वती नंदन हे परमेश जय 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 देवा गणेश जय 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 देवा गणेश जय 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 देवा गणेश
गोपाल गोपाला
सूरा सुखिनो भवन्तु समस्तलोका सुखिनो भवन्तु समस्तलोका सुखिनो भवन्तु शान्ति शान्ति शान्ति